सरस्वती नमस्तुभ्यं वरदे कामरूपिणी विद्यारंभं करिष्यामि सिद्धिर्भवतु मे सदा। ध्वनेः स्वरूपम् इति पाठ्यांशः। तत्र द्वितीयः भागः। पाठ्यांशस्य तत्त्वानि ध्वनिसिद्धान्तः, ध्वनिस्वरूपविचारः, ध्वनिविरोधिसिद्धान्तखण्डनम्। ध्वनेः आविष्कारः। भारतीयसाहित्यशास्त्रेतिहासे नूनं कार्यमिदम् आचार्येण आनन्दवर्धनेन सम्पादितम्। साहित्यसिद्धान्तेष्वेव ध्वन्याख्यः कश्चन नवीनः शब्दः तेन प्रयुक्तः। ध्वनिस्तु प्रतीयमानार्थः एव। एवं स्थिते सोऽयं प्रतीयमानार्थः प्राचीनानाम् आक्षेप, अप्रस्तुतप्रशंसा, समासोक्ति, व्याजस्तुत्यादि अलङ्कारेषु विद्यत एवेति आचार्येण आनन्दवर्धनेन सङ्केतितः। रसगङ्गाधरकारेण तु पर्यायोक्तप्रकारेण विषयोऽयम् अङ्गीकृतः। तद्यथा ध्वनिकारात् प्राचीनैः भामहोद्भटप्रभृतिभिः स्वग्रन्थेषु कुत्रापि ध्वनिगुणीभूतव्यङ्ग्यादिशब्दाः न प्रयुक्ताः इत्येतावतैव तैः ध्वन्यादयो न स्वीक्रियन्ते इत्याधुनिकानां वाचोयुक्तिः अयुक्तैव। अतः समासोक्ति, व्याजस्तुति, अप्रस्तुतप्रशंसाद्यलङ्कारनिरूपणे कियन्तोऽपि गुणीभूतव्यङ्ग्यप्रभेदाः तैरपि निरूपिताः। अपरञ्च सर्वोऽपि व्यङ्ग्यप्रपञ्चः तैः पर्यायोक्तकुक्षो निक्षिप्तः। न ह्यनुभवसिद्धो अर्थो बालेनाप्यवह्नोतुं शक्यते। ध्वन्यादिशब्दैः परं व्यवहारो न कृतः। न ह्येतावता अनङ्गीकारो भवति। प्राधान्यादलङ्कार्यो हि ध्वनिः। अलङ्कारस्य पर्यायोक्तस्य कुक्षौ कथङ्कारं निविशताम् इति तु विचारान्तरम्। आनन्दवर्धनाचार्येणापि विषयोऽयं संसूचित एव आसीत्। यद्यपि ध्वनिशब्दसङ्कीर्तनेन काव्यलक्षणविधायिभिः गुणवृत्तिरन्यो वा न कश्चित् प्रकारः प्रकाशितः, तथापि अमुख्यवृत्त्या काव्येषु व्यवहारं दर्शयता ध्वनिमार्गो मनाक् स्पृष्टोऽपि न लक्षितः इति विषयेऽस्मिन् लोचनव्याख्यानमपि पठनीयं भवति। ध्वनेः विविधार्थेषु प्रयोगः। ध्वन्यालोके ध्वनेः प्रयोगः पञ्चसु अर्थेषु कृतः इति तद्ग्रन्थपरिशीलनेन ज्ञायते। ते यथा व्यङ्ग्यार्थः, वाचकशब्दः, वाच्यार्थः, व्यञ्जनाव्यापारः, काव्यम्। प्रोक्तमेव आचार्य अभिनवगुप्तेन अर्थो वा शब्दो वा व्यापारो वा अर्थोऽपि वाच्यो वा ध्वनतीति, शब्दोऽप्येवं व्यङ्ग्यो वा ध्वन्यत इति, व्यापारो वा शब्दार्थयोर्ध्वननमिति। कारिकया तु प्राधान्येन समुदाय एव काव्यरूपो मुख्यतया ध्वनिरिति प्रतिपादितम्। इत्थं विशदीकृत्य पुनः आचार्याः कथयन्ति यत् तेन वाच्योऽपि ध्वनिः, वाचकोऽपि शब्दो ध्वनिः, द्वयोरपि व्यञ्जकत्वं ध्वनतीति कृत्वा सम्मिश्रते विभावानुभावसंवलनयेति व्यङ्ग्योऽपि ध्वनिः ध्वन्यते इति कृत्वा शब्दनं शब्दः शब्दव्यापारः न चासा वभिधारूपः अपि त्वात्मभूतः सोऽपि ध्वनिः। काव्यमिति व्यपदेशरूपो अर्थो सोऽपि ध्वनिः उक्तप्रकारध्वनिचतुष्टयमयत्वात् इति लोचनम्। अनन्तरम् आचार्यैः एवोक्तं पञ्चधापि ध्वनिशब्दार्थो येन, यत्र, यतो, यस्य, यस्मै इति बहुव्रीह्या अर्थाश्रयेण यथोचितं सामानाधिकरण्यं सुयोज्यम् इति लोचनम्। ध्वनिकारः। ध्वनिसम्प्रदायस्य अस्य प्रवर्तकः आचार्यः आनन्दवर्धनः आसीत्। आचार्योऽयं न केवलं साहित्यशास्त्रस्य मर्मज्ञः एव, परन्तु परमधार्मिको भक्तश्च आसीत्। अत एव स्वशास्त्रं मुक्तिप्रदायकेन मङ्गलश्लोकेन समारब्धवान्। आचार्यस्य शैली एव एतादृशी प्रभावशालिनी यत् शास्त्रस्यास्य पठितारः सर्वेपि आचार्यैः प्रतिपादितं सिद्धान्तं स्वीकरिष्यन्त्येव। शास्त्रेऽस्मिन् आचार्यैः विविधैः युक्तिभिः ध्वनिसिद्धान्तः प्रत्यपादि। प्रतीयमानार्थः।
तत्रादौ प्रतिपादितं यत् काव्यस्य आत्मा ध्वनिरिति काव्यतत्त्वविद्भिः आचार्यैः प्रागेव प्रतिपादितं। न केवलं प्रतिपादितम् अपितु सम्यक् रूपेण प्रकटीकृतं। तथापि केचन ध्वनिनामकम् अपूर्वं तत्त्वं किमपि नास्तीति ऊचुः। तदर्थमेव आचार्यैः ध्वनेः स्वरूपं प्रतिपादितम्। अनेन सौन्दर्यपूर्णेन प्रतिपादनेन सहृदयानां मनःप्रीतिर्भवेदित्याचार्याणाम् अभिप्रायः। ध्वनिर्नामकः इति विचार्यमाने वाच्यादर्थात् भिन्नः चमत्कारपूर्णः कश्चन नवीनः अर्थविशेषः एव ध्वनिरिति ज्ञातव्यम्। एतादृशेन सहृदयाह्लादकारिणा अर्थेन पूर्णं काव्यमेव ध्वनिकाव्यम्। आचार्यैः प्रतिपादितं यत् सहृदयश्लाघ्यस्य अर्थविशेषस्य भेदद्वयं भवति। तद्यथा योऽर्थः सहृदयश्लाघ्यः काव्यात्मेति व्यवस्थितः वाच्यप्रतीयमानाख्यौ तस्य भेदाबुभौ स्मृतौ। अयमेव अर्थः काव्यात्मरूपेण राजते। अर्थस्यास्य भेदद्वयं विद्यते। एकः वाच्यः अन्यश्च प्रतीयमानः। एवं स्थिते वाच्यः अर्थः कीदृशः, तस्य के प्रकाराः भवन्ति, कथञ्च अयमर्थः काव्यस्य जीवातुरूपेण प्रकाशते इत्यादि विषयाः अन्यैः पूर्ववर्तिभिः आलङ्कारिकैः विशदीकृताः। यतो हि तेषाम् आचार्याणां मते वाच एव प्रधानतमः आसीत्। अत्रापि पुनरिमे विषयाः यदि प्रतिपादयिष्यन्ते केवलं तच्चर्वितचर्वणं भविष्यति, पिष्ठपेचनं वा भविष्यति। प्रतीयमानस्य पुनः अर्थस्य विषये अन्यैः पूर्ववर्तिभिः आचार्यैः नोक्तं किञ्चित्। अथवा कथं वक्तुं शक्यते, प्रतीयमानः कश्चन अर्थः अस्तीति स च काव्यस्य प्राणभूतः इति वाच्यार्थासक्तमानसाः कथं वा ज्ञातुं समर्थाः भवेयुः। अतः आचार्यैः आनन्दवर्धनैः प्रतीयमानस्य अर्थस्य विषये विशेषविचारः कृतः। उक्तञ्च प्रतीयमानं पुनरन्यदेव वस्त्वस्ति वाणीषु महाकवीनां यत्तत्प्रसिद्धावयवातिरिक्तं विभाति लावण्यमिवाङ्गनासु। अर्थात् महाकवीनां वाणीषु प्रतीयमानाख्यम् अन्यदेव वस्त्वस्ति, अंगनासु निखिलावयवव्यतिरिक्तं लावण्यं येन प्रकारेण विभाति तेनैव प्रकारेण अलङ्कारादि विविधावयवव्यतिरिक्तं प्रतीयमानाख्यं वस्तु अपि काव्येषु विभाति। काव्यमपि कन्यया सदृशं भवति। अतएव तत् काव्यं काव्यकान्ता इत्युच्यते। इत्थम् आचार्यैः या तुलना कृता तया च तुलनया यस्य विशिष्टस्य अर्थस्य प्रतिपादनं कृतं तदपूर्वमेव प्रतिभाति। समग्रेऽपि ध्वन्यालोके इयमेव रीतिः प्रचलिता। ध्वनिरिति अपूर्वोऽयं विषयः। ध्वनिशब्दश्रवणसमनन्तरमेव जिज्ञासा उदेति कोऽयं ध्वनिरिति। वस्तुतः प्रतीयमानार्थः एव ध्वनिः। परन्तु आचार्यैः ध्वनेस्तावत् लक्षणं सुष्ठु प्रतिपादितम्। यत्रार्थशब्दो वा तमर्थमुपसर्जनीकृतस्वार्थौ व्यङ्क्तः काव्यविशेषः सध्वनिरिति सूरिभिः कथितः। वस्तुतः ध्वनिरिति विशिष्टं किञ्चित् काव्यं। काव्येऽस्मिन् वाचकः शब्दः स्वीयमर्थं वाच्यञ्च आत्मानं गौणं कृत्वा तस्य प्रतीयमानस्य अर्थस्य प्रतीतिं कुरुतः। प्रतीयमानार्थोऽयं ललनालावण्यप्रख्यः सारभूतः सहृदयश्लाघ्यः चमत्कारकारी अर्थः, येन साधारणं काव्यं महाकाव्यं भवितुं शक्नुयात्। व्यङ्ग्यार्थः गौणो भूत्वा व्यञ्जनाम् अभिव्यञ्जयति इत्युक्ते व्यङ्ग्यार्थः, वाच्यार्थः गौणो भूत्वा व्यञ्जनाम् अभिव्यञ्जयति इत्युक्ते वाच्यार्थः आत्मानं व्यञ्जकं करोति इत्यर्थः। अनेन प्रकारेण श्लोकस्यास्य सारांशो भवति यत् यस्मिन् काव्ये व्यङ्ग्यार्थस्य प्राधान्यम् अर्थात् व्यङ्ग्यार्थः वाच्यार्थापेक्षया शोभावान् भवति काव्यं तत् ध्वनिकाव्यमित्युच्यते। इत्थं विविच्यमाने सति आचार्यः व्यङ्ग्यप्रधाने काव्ये
ध्वनिपदप्रयोगं कृतवानिति ज्ञायते। लोचने अयमेव विषयः विशदीकृतः। कारिकया तु प्राधान्येन समुदाय एव काव्यरूपो मुख्यतया ध्वनिरिति प्रतिपादितम् इति। विषयस्यास्य समर्थनम् अन्यवाक्यमपि विषयस्यास्य समर्थकम् अन्यवाक्यमपि विद्यते। तत्परावेव शब्दार्थौ यत्र व्यङ्ग्यं प्रतिस्थितौ ध्वनेः स एव विषयः मन्तव्यः संकरोज्झितः। श्लोकेऽस्मिन्नपि प्रयुक्तस्य यत्र इत्यस्य शब्दस्य यस्मिन् काव्ये इत्यर्थः। अपरञ्च ध्वन्यालोके एव उक्तं विमतिविषयो य आसीत् मनीषिणां सततमविदितस्तत्सतत्वः ध्वनिसंज्ञितः प्रकारः काव्यस्य व्यञ्जितः सोऽयम् इति। अस्मिन् श्लोके प्रयुक्तस्यापि ध्वनिसंज्ञितः प्रकारः काव्यस्य इत्यस्य वाक्यस्य अयमेव अर्थः। अनेन विधिना ध्वनिर्नाम ध्वनिकाव्यमेवेति स्वीकर्तव्यम्। अपरस्मिन्नपि सन्दर्भे विषयोऽयं प्रतिपादितः यत् प्राप्तपरिणतीनां तु ध्वनिरेव काव्यम् इति। तथा च व्यङ्ग्यविषयो अङ्गी ध्वनिरिति कथितः इत्यस्मिन्नपि वाक्ये ध्वनिशब्दः काव्यविशेषे एव प्रयुक्तः। इत्थं यद्यपि प्रतीयमानार्थः एव ध्वनिः तथापि ईदृशस्य प्रतीयमानार्थस्य वाहकं काव्यमेव ध्वनिरिति मन्तव्यम्। उक्तमेव ध्वन्यालोके व्यङ्ग्योऽर्थो ललना लावण्यप्रख्यो यः प्रतिपादितः तस्य प्राधान्ये ध्वनिरित्युक्तम्। अप्राधान्ये तु गुणीभूतव्यङ्ग्यो नाम काव्यभेदः प्रकल्प्यते इति। अस्मिन्नपि वाक्ये गुणीभूतव्यङ्ग्यो नाम काव्यभेदः इति कथने काव्यभेदः इति प्रयोगे ध्वनिशब्दः काव्यार्थे एव प्रयुक्तः। व्यङ्ग्यार्थस्य प्राधान्ये ध्वनिसंज्ञितः काव्यप्रकारः इत्यस्मिन् वाक्येपि ध्वनिशब्दः काव्यार्थे एव प्रयुक्तः। एवम् उपरि प्रदत्तेषु सर्वेष्वपि आनन्दवर्धनाचार्याणां वाक्येषु ध्वनिशब्दः काव्यार्थे एव प्रयुक्तः। अन्यस्मिन्नपि कस्मिंश्चित् सन्दर्भे ध्वनिशब्दप्रयोगः स्पष्टतया काव्यार्थे एव प्रयुक्तः ध्वन्यालोके तद्यथा रसभाव तदाभास तत्प्रशमलक्षणं मुख्यमर्थमनुवर्तमानाः यत्र शब्दार्थालङ्काराः गुणाश्च परस्परं ध्वन्यपेक्षया विभिन्नरूपाः व्यवस्थिताः तत्र काव्ये ध्वनिरिति व्यपदेशः इति। ध्वनिशब्दः परन्तु ध्वन्यालोकस्य परिशीलनेन ध्वनिशब्दः न केवलं ध्वनिकाव्यार्थे अपितु अन्येष्वपि अर्थेषु कृत इति ज्ञायते। तेषु अन्येष्वर्थेषु व्यङ्ग्यार्थः प्रधानः। व्यङ्ग्यार्थे ध्वनिशब्दः बहुधा प्रयुक्तः आनन्दवर्धनाचार्यैः। काव्यस्यात्मा ध्वनिरिति इत्यस्मिन् श्लोके आत्मा काव्यस्य अर्थः एवेति आनन्दवर्धनाचार्याणां मतं। तेषां मते यदि काव्यस्य जीवातुभूतः कश्चिदर्थो भवति तर्हि सः प्रतीयमानः एव इति। अनेन प्रकारेण काव्यात्मरूपेण गृहीतः ध्वनिपदार्थः कश्चन काव्यप्रकारः न भवति, परन्तु काव्यस्यैव एकः विशिष्टः अंशः भवति इति व्यवस्थितम्। विषयेऽस्मिन् आनन्दवर्धनाचार्याणां सम्मतिरासीदिति अन्यैः तत्रस्थैः वाक्यैः ज्ञायते। मुख्यतया प्रकाशमानो व्यङ्ग्योऽर्थो ध्वनिरात्मा इत्येकं वाक्यम्। वस्तुतः ध्वन्यालोकस्य प्रथमश्लोके एव काव्यस्यात्मा ध्वनिरिति उक्तम्। काव्यस्यात्मा च रसादिरूप एव अर्थः इति। अनेन ज्ञायते यत् ध्वनिकृता स्वयमेव ध्वनिरर्थरूपेण स्वीकृतः, अर्थात् ध्वनिः व्यङ्ग्यार्थस्य पर्यायरूपेण स्वीकृतः। अतएव ध्वनिकाव्यरूप उद्यानस्य अतएव ध्वनिः काव्यरूपोद्यानस्य कल्पतरुर्भवति। तद्यथा काव्याख्येऽखिलसौख्यधाम्नि विबुधोद्याने ध्वनिर्दर्शितः सोऽयं कल्पतरूपमानमहिमा भोग्योऽस्तु भव्यात्मनाम् इति। ध्वन्यालोके ध्वनिशब्दः व्यञ्जकरूपेणापि प्रयुक्तः। तद्यथा पदानामपि व्यञ्जकत्वमुखेन व्यवस्थितो ध्वनिव्यवहारः इति। यस्य तु विवक्षितत्वेन व्यङ्ग्यस्य स्थितिः तद्व्यञ्जकत्वं ध्वनिव्यवहारस्य प्रयोजकम् इत्यपि। अपरञ्च उक्त्यन्तरेण यच्चारुत्वप्रकाशनम् अशक्यं तत्प्रकाशयन् शब्दः व्यञ्जकतां प्राप्य ध्वनिरित्यस्य वाचकस्य वाच्यो भवति। उक्त्यन्तरेणाशक्यं यच्चारुत्वं प्रकाशयन् शब्दो व्यञ्जकतां बिभ्रद्ध्वनियुक्ते विषयी भवेत्। अस्यैव विषयस्य समर्थनं
अन्यस्मिन् श्लोके कृतं तत् यथा रूढा ये विषयेन यत्र शब्दास्व विषयादपि लावण्याद्याः प्रयुक्तास्ते न भवन्ति पदं ध्वनिः। अपि च अव्युत्पत्तेश्च शक्तेर्वा निबन्धो यः स्खलद्गतेः शब्दस्य स च न ज्ञेयः सूरिभिः विषयो ध्वनेः इति। ध्वनिशब्दप्रयोगः अनेन प्रकारेण स्पष्टमेव यत् ध्वनिकारेण ध्वनिशब्दप्रयोगः विभिन्नेषु अर्थेषु कृतः इति। परन्तु तथापि विभिन्नाः प्रयोगाः इमे परस्परविरुद्धाः इति तु वक्तुं न शक्यते। एतेषां सर्वेषां हि अर्थानां समन्वयं ध्वनिकारः एव कृतवान् स्वीयेन पाण्डित्येन प्रज्ञया च। तत् कथमिति सम्प्रति पश्यामः। काव्यं ध्वनिरिति व्यञ्जकपदानि च ध्वनिरिति च कथने नास्ति कश्चन विरोधः। अस्योत्तरम् आचार्यैः प्रदत्तमेव। पदं काव्यस्यैव अङ्गभूतमिति कृत्वा अन्वे व्यतिरेकिभ्याम् एकांशभूतेष्वपि पदेषु ध्वनिव्यवहारः प्रतिष्ठितः भवति। परन्तु ध्वनिः काव्यस्य आत्मेति स्वीकृतः इति कारणेन ध्वनेरर्थो भवति यत् ध्वन्यमानः अर्थः एव, अर्थात् व्यङ्ग्यार्थः एव ध्वनिरिति। यस्मिन् काव्ये ईदृशो ध्वनिः अर्थात् व्यङ्ग्यार्थः एव प्रधानरूपेण व्यञ्जितो भवति तत् सम्पूर्णं काव्यमेव ध्वनिकाव्यमिति व्यपदिश्यते। प्राधान्येन व्यपदेशाः भवन्ति इति न्यायात्। उक्तमेव यत् यत्र व्यङ्ग्यपरत्वेनैव वाच्यस्य व्यवस्थानं तत्र व्यङ्ग्यमुखेनैव व्यपदेशो युक्तः इति ध्वन्यालोके। तथा च व्यञ्जकत्वसाम्यात् ध्वनिः इत्यनया दृष्ट्या च काव्यं तत् ध्वनिकाव्यमिति व्यपदिश्यते। एतादृश्यां स्थितौ सम्पूर्णमपि काव्यं रसादिरूपमर्थं व्यञ्जयत् व्यञ्जकत्वं बिभर्ति। यदि व्यङ्ग्यमर्थं ध्वनिरूपेण स्वीकुर्मः तर्हि तस्यार्थस्य प्राप्त्यर्थं साधुरूपेण यो व्यञ्जनाव्यापारः स्वीकृतः तमपि व्यापारम् उपचारतः ध्वनिरिति तु वक्तुं शक्नुमः। अथ अभाववादाः। एतादृशस्यापि परमविशिष्टस्य ध्वनेः अभावं केचिदाहुः। ध्वनिकारः सर्वप्रथमं ध्वनिविरोधिनां त्रीन् पूर्वपक्षान् निर्दिशति। अभाववादिनः एते ध्वनेः साक्षात् विरोधिनः। भाक्तवादिनः एते ध्वनिं लक्षणायाम् अन्तर्भावयन्ति। अनिर्वचनीयवादिनः एते ध्वनिं स्वीकुर्वन्ति परन्तु ध्वनेः स्वरूपं गिराम् अगोचरम् अनिर्वचनीयमेवेति व्यपदिशन्ति। एतेषां मतं प्रस्तुवन् ध्वनिकारः जगदुः इति एतत् पदं प्रयुङ्क्ते। जगदुरिति परोक्षभूतकालिकं लिट्लकारं प्रयुज्य सूचयितुमिच्छति यत् एते अभाववादिनो ध्वनिकारस्य समक्षं नैवासन् इति। ध्वनिकारः तेषां मतमपि स्वयं न कुत्रापि श्रुतवान्, केवलं तेषां मतानां सम्भावनां कुर्वन् चिखण्डयति। लोचने विषयोऽयं स्पष्टीकृतः। न च अस्माभिः अभाववादिनां विकल्पाः श्रुताः किन्तु सम्भाव्य दूषयिष्यन्ते। अतो भूतकालोन्मेषात् परोक्षादि विशिष्ट अद्यतनत्व प्रतिभानाभावाच्च लिटा जगदुरित्ययं प्रयोगः कृतः इति लोचनम्। विषयमेनं विशदीकर्तुमेव ध्वनिकारेण वृत्तौ जगदुः इत्यस्य पदस्य व्याख्यानम् आचक्षीरन् इत्यनेन लिङ्लकार प्रयुक्तेन पदेन कृतम्। अर्थात् कथ्यासुः उच्चासुः इत्यर्थः। अनेन ज्ञायते यत् ध्वन्यभाववादाः केवलं सम्भाविताः एव न तु वास्तविकाः इति। ध्वनिविरोधिनः परन्तु ध्वन्यभावसूचकानां पक्षानां सर्वथा निर्मूलत्वं स्वीकर्तुं न शक्यते। यतोहि
ध्वन्यभाववादिनः कस्यचित् विपश्चितः मनोरथनाम्नः कवेः मतं ध्वनिकारेण स्वग्रन्थे समुपस्थापितं। तद्यथा यस्मिन्नस्ति न वस्तु किञ्चन मनः प्रह्लादिसालङ्कृति व्युत्पन्नैरचितं न चैव वचनैर्वक्रोक्तिशून्यं च यत् काव्यं तद्ध्वनिना समन्वितमिति प्रीत्या प्रशंसन् जडो नो विद्मोऽभिददाति किं सुमतिना पृष्ठस्वरूपं ध्वनेः। वस्तुतः ध्वनिकारः स्वयं चिन्तयति यत् ध्वनिमार्गोऽयं परमरमणीयः नूतनश्चायं मार्गः। नवीनं तत्राप्येतादृशं परमरमणीयं सिद्धान्तम् इदं प्रथमतया विदुषां समवाये यदि समुपस्थापयिष्यामि तर्हि केचित् असहिष्णुतया स्वीयाभिः कलुषितबुद्धिभिः ध्वनिसिद्धान्तस्य विरोधं कुर्युः। अनेन कारणेन तेषां विदुषाम् अभाववादान् प्रथमं सम्भावयति, सम्भाव्य च सविस्तरं निर्मूलयति। इत्थं तेषां मतखण्डनं कुर्वन्नेव ध्वनिसिद्धान्तं सुदृढं करोति आचार्यः। तत्र प्रथमाभाववादी कथयति यत् हे ध्वनिवादिन् भवता प्रतिपादितं यत् ध्वनिः चारुत्वशालीति, परन्तु समग्रस्य काव्यतत्त्वस्य विश्लेषणे कृतेपि ध्वनिर्नामकोऽयं पदार्थः नोपलभ्यते। यतो हि काव्यस्य तावत् शरीरं शब्दार्थौ शब्दचारुत्वसम्पादकाः अनुप्रासादयः शब्दालङ्काराः, अर्थचारुत्वसम्पादकाः उपमादयः प्रसिद्धाः एव। वर्णसङ्घटनाधर्माः माधुर्यादयः गुणाः अपि अस्माभिः ज्ञायन्ते। तदनतिरिक्तहेतवः वृत्तयो रीतयश्च ज्ञायन्ते एव। तेषु न कुत्रापि ध्वनिनामकोऽयं दृष्टः, तस्मात् कोऽयं ध्वनिः? प्रसिद्धप्रस्थाने न दृष्टः ध्वनिः अयं, तथा च प्रसिद्धप्रस्थानव्यतिरेकिनः न काव्यत्वम्। यदि भवान् कथयिष्यति प्रसिद्धप्रस्थानभिन्नः सन्नपि चारुत्वविशिष्टोऽयं ध्वनिरिति, तथापि नाङ्गीकुर्मः। यतो हि यत्र यत्र प्रसिद्धप्रस्थानत्वं तत्र तत्रैव काव्यत्वं। प्रसिद्धप्रस्थानं व्यतिरेकिनः काव्यत्वहानिः भवति इति। तत्र लोचनकारः प्रसिद्धप्रस्थानं विशदीकरोति। प्रसिद्धं प्रस्थानं शब्दार्थौ तद्गुणालङ्काराश्च इति लोचनम्। अन्ये चिन्तयन्ति यत् ध्वनिः भक्तावेव अन्तर्भवति इति। तत्र भक्तिरिति लक्षणं। मीमांसकाः इमामेव गौणीवृत्तिमाहुः। पूर्वाचार्याः ध्वनिसिद्धान्तश्च। यद्यपि ध्वनिकारस्य पूर्ववर्तिभिः आचार्यैः ध्वनिर्लक्षणायाम् अन्तर्भवति इति न प्रतिपादितं, तथापि ते शब्दस्य यः अभिधेयार्थः भवति तदतिरिक्तम् अन्यमप्यर्थं स्वीकृतवन्तः। उदाहरणार्थं भामहविवरणकारेण उद्भटेन मुख्यभूतादभिधा अतिरिक्तः अन्यः व्यापारः गुणवृत्तिनामकः स्वीकृतः। तद्यथा शब्दानाम् अभिधा व्यापारो मुख्यो गुणवृत्तिश्च इति भट्टोद्भटः दोचन्। वामनेनापि सादृश्याल्लक्षणा स्वीकृता। तद्यथा वामनोऽपि सादृश्याल्लक्षणा वक्रोक्तिः लोचनं। परन्तु कोऽप्याचार्यः ध्वनिगुणवृत्त्योः समानाधिकरण्यं न स्वीकृतवान्। कोऽप्याचार्यः ध्वनिगुणवृत्त्योः समानाधिकरण्यं न स्वीकृतवान्। अलक्षणीयतावादिनस्तु ध्वनेः अस्तित्वम् अङ्गीकुर्वन्तः एव तत् लक्षणगम्यं न मन्वते, सहृदये संवेद्यमेव आचक्ष्यते। परन्तु रामायण महाभारतादि ऐतिहासिककाव्यप्रमाणेन ध्वनिरस्ति इति सिद्ध्यति। अपरञ्च अस्य महत्त्वभूतस्य ध्वनेरेव प्रयोगेन सामान्याः मान्याः जाताः कवयः महाकवयो जाताः। सामान्यकविभिः महाकवित्वलाभः समधिगतः। किमधिकं प्रतीयमानापर नामधेयस्यास्य ध्वनेः प्रयोगेनैव संसारेऽस्मिन् कालिदासादयः द्वित्राः पञ्चशाः वा महाकवये इति गण्यन्ते। अन्ये सर्वेपि सामान्यकवयः एव। इत्थं साहित्यशास्त्रे सर्वाधिकविशिष्टः ध्वनिसम्प्रदायः एव। यद्यपि ध्वनिसम्प्रदायात् पूर्वम् अन्ये सम्प्रदायाः सिद्धान्ताश्च काव्यतत्त्वान्वेषणपराः आसन्,
परन्तु ते सर्वेपि ध्वनिसम्प्रदायस्य उत्पत्त्यनन्तरं ध्वनिप्रकाशाभिभूताः जाताः। ध्वनिरेव ध्वस्तध्वान्तस्थन् प्रभाकरवत् साहित्याकाशे सततोज्वलो जातः। ध्वनिसम्प्रदाय प्रतिष्ठापनानन्तरं ये आचार्याः समागताः ते सर्वेपि ध्वनिसम्प्रदायस्यैव अनुगन्तारः, तत्प्रकाशकाश्च तत्प्रशंसकाश्च अभूवन् इति शम्। धन्यवादाः।